ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। तत्र अस्माकं क्रमे अपत्याधिकारप्रकरणस्य 32 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सर्वादौ नामपूर्वोपत्तेवर्मणः इति सूत्रस्थः विचारः उपसंहृतः। तत्र प्रत्युदाहरणविचाराः अवशिष्टाः आसन्। मा पूर्वः किं सौत्वनः अपत्ये किं चर्मणा परिवृतश्चार्मणोऽर्थः अवर्मणः किं चक्रवर्मणोपत्यं चाक्रवर्मणः इति इमानि प्रत्युदाहरणानि पठितानि। ततः अनन्तरं वार्तिकं वाहितनाम्न इति वाच्यम् इति वार्तिकं पठितम्। हैतनामः हैतनामनः इति उदाहरणद्वयं तत्र अस्माभिः साधितं। ततश्च सूत्रं पठितं ब्राह्मो जातौ इति। ब्राह्मो जातौ इति सूत्रे विशिष्टाः विचाराः केचन कृताः। पाठभेदचर्चा तत्र कृता। कौमुद्यां पाठानुसारं तत्र ब्राह्मो जातौ इत्यत्र ब्राह्मः इति एकं सूत्रं साधितं। द्वितीयञ्च जातौ इति सूत्रं कृतं। योगविभागः कश्चन तत्र आश्रितः। योगविभागः इष्टसिद्ध्यर्थकः भवति इति अस्माभिः ज्ञातमेव। तेन अनपत्ये गम्यमाने अपि ब्राह्मं हविः इत्यादीनि रूपाणि सिद्ध्यन्ति। ब्राह्मः इत्येतावदेव सूत्रे कृते। पुनः जातौ अपि तत्र ब्रह्मणः अपत्यं ब्राह्मणः इत्यादीनि रूपाणि अपि सिद्ध्यन्ति इति अस्माभिः तत्र पठितम्। तत्र गतपाठे एकं प्रत्युदाहरणं त्यक्तम् अभूत् इति अहं चिन्तयामि। अस्तु, तद् अग्रिमपाठस्य आरम्भसमये अधुनैव वक्ष्यामः। ततः परम् अस्माभिः औक्षमनपत्ये नाम औक्षम् अनपत्ये नाम अनपत्यार्थे तत्र औक्षम् इति टिलोपः निपात्यते अणिपरतः। नाम अन् इति यः प्रकृतिभावः प्राप्तः सः न भवति इत्यर्थः। ततश्च तत्र अस्माभिः औक्षम् इत्यस्य रूपस्य सिद्धिः कृता। टिलोपः अत्र कृतः। औक्षं पदम्। अनपत्ये तु औक्षणः इति रूपं साधनीयं वर्तते। तत्र प्रकृतिभावः यः कृतः अन् इति यः लब्धः नाम तस्य नस्तद्धिते इत्यनेन लोपः न भवति इति। परन्तु प्रयोगः औक्षणः इति नापेक्षितः। प्रयोगः औक्ष्णः इति अपेक्षितः। नाम क्ष इत्यत्र अकारः नापेक्षितः, अकारराहित्यम् अपेक्षितम् इति। तत्र टिभागः यः अस्ति अन् तस्य तु अन् इत्यनेन प्रकृतिभावः भवत्येव खलु अनपत्ये अर्थे गम्यमाने। अपत्ये तु टिलोपः भवत्येव, परन्तु अनपत्ये प्रकृतिभावः अन् इत्यनेन भवत्येव खलु। अतः तत्र अन् इत्यस्य यदा प्रकृतिभाववचनं कृतमेव तर्हि तस्य अकारस्य लोपः न खलु स्यात्। अकारस्य लोपः यदि न स्यात् तर्हि
औक्ष्णः इति रूपं कथं सिद्ध्येत्? औक्षणः इति रूपं स्यात्। अतः औक्ष्णः इत्यस्यापि रूपसिद्धिः भवतु। तदर्थमिदानीम् अस्माभिः अग्रिमं सूत्रम् आरब्धव्यं वर्तते। समीचीनम्। एतावान् विषयः अस्माभिः गतपाठे पठितः। तत्र गतपाठे एकं प्रत्युदाहरणं मया त्यक्तम् इति अहं स्मरामि। तस्य सम्पूर्तिः अधुना क्रियते। गतसूत्रे द्वितीयं सूत्रं यत् कृतं किं जातौ, तत्र तस्य च अर्थः कृतः अपत्ये जातौ अणि ब्रह्मणः टिलोपः न स्यात् इति। तत्र उक्तम् अपत्ये किम्? तत्र उच्यते ब्राह्मी औषधिः इति। औषधिः वर्तते, तन्नाम ब्राह्मणी इति अस्ति, ब्राह्मी इति अस्ति। अत्र अपत्यार्थः नास्ति इति स्मर्तव्यम्, एवं खलु? अपत्यार्थभावे तत्र अन् यः अस्ति तस्य टिलोपनिषेधः अपि न भवति, अर्थात् टिलोपः भवत्येव इति, खलु? अतः ब्राह्मी इति भवति। तत्र अपत्यार्थकः अण् नास्ति, अपत्यार्थकभिन्नः अण् अस्ति। कस्मिन् अर्थे सः अण् अस्ति इति तु द्रष्टव्यम्। तत्र व्याख्यात्रापि तद्विषये चिन्तनं न कृतं वर्तते। तत्त्वबोधिन्यामपि तत्र चिन्तनं न कृतं वर्तते। तर्हि अस्माभिः स्वयमेव अत्र युक्त्या ऊहा कर्तव्या, कस्मिन् अर्थे कः प्रत्ययः स्यात्। तर्हि अत्र सामान्येन तस्येदम् इति कथयामः। ब्रह्मणः इदम् अथवा ब्रह्मणः इयं का ओषधिः इति। ओषधिशब्दः एकवारं द्रष्टव्यः अस्ति मया, यतः तत्र संशयः जायते यत् अयं शब्दः पुल्लिङ्गे वा स्त्रीलिङ्गे वा इति। स्त्रीलिङ्गे एव अस्ति कोशे। तत्र ओष इति उपपदे धा बुधायधारणपोषणयोः इत्यस्मात् किप् प्रत्ययः भवति। यद्यपि किप् प्रत्ययान्ताः पुल्लिङ्गे भवन्ति, परन्तु ओषः धीयते अत्र इति अधिकरणशक्त्या प्रायः इदम् अधिकरणं स्त्रियां विवक्षितं स्यात् इति कृत्वा ओषधिशब्दः तत्र कल्पद्रुमकारेण स्त्रियां प्रतिपाद्यमानः अस्ति। भवतु नाम तस्य किं स्वारस्यम् अथवा कोशान्तरमपि एकवारं द्रष्टव्यं। कदाचित् लिङ्गान्तरे अपि इदं स्यात्, परन्तु प्रकृतग्रन्थः अपि तत्र प्रमाणभूतः भवति यत् ओषधि इति शब्दः अत्र पुल्लिङ्गे अस्ति। अन्यथा उदधिः, जलधिः, पयोधिः, उपाधिः, निधिः एते शब्दाः पुल्लिङ्गे भवन्ति किप् प्रत्ययान्ताः इति अनुशासनमपि वर्तते, लिङ्गानुशासनमपि तत्र वर्तते। भवतु नाम तर्हि ब्रह्मणः इयम् इत्यस्मिन् अर्थे तस्येदम् इत्यनेन अणप्रत्ययः अत्र अवगन्तव्यः। अत्र अपत्यार्थः नास्ति इति कृत्वा अन् यः वर्तते
तस्य प्रकृतिभावः न भवति, अर्थात् टिलोपस्य निषेधः न भवति, अपि तु टिलोपः भवत्येव इति। अतः ब्रह्मन् अण इत्यवस्थायाम् आदिवृद्धिः, टिलोपः, एवं खलु, केन नस्तद्धिते इत्यनेन। ततश्च ब्राह्म स्त्रियां टिड्ढाणयदोषजित्यनेन, परन्तु सत्यम्, अपत्यत्वं नास्ति, जातित्वं तु स्यात्। जातित्वं यदि अस्ति तर्हि तु जातेरस्त्री इत्यादिना ङीष् वक्तव्यः। जातित्वे यदि आपत्तौ तर्हि तु टिड्ढाण इत्यनेन ङीप् वक्तव्यः। यतः प्रत्युदाहरणम् इदम् अस्माभिः केवलम् अपत्ये किम् इति पृष्ट्वा एव आरब्धं वर्तते। अपत्ये जातौ किम् इति पृष्ट्वा आरब्धं वर्तते। अतः तत्र स्त्रीप्रत्ययः यदि जातित्वे आपत्तिः अस्ति तर्हि टिड्ढाणे अण्णं दत्वात् स्त्रीलिङ्गं तु अत्र सिद्ध्यत्येव इति। समीचीनम् इति एषः इदं प्रत्युदाहरणं गतपाठे मया प्रायः त्यक्तम् इति कृत्वा अधुना उक्तम्। इदानीं वयम् अग्रिमस्य पाठस्य अत्र आरम्भं कुर्मः। 33 पाठः, अग्रिमः पाठः इदानीम् अपत्याधिकारप्रकरणस्य भवति आरब्धः। तत्र किमुच्यते चेत्, अस्माकं विचारः आसीत् उक्षणः अपत्यम् औक्षणः इति रूपं भवति। तत्र उक्षन् इति शब्दात् अणप्रत्ययः, एवं खलु। तत्र वस्तुतः पूर्वं किमुक्तम्, औक्षमनपत्ये नाम औक्षम् अनपत्ये नाम टिलोपः अनपत्यार्थे एव निपात्यते। अनपत्यार्थः यत्र नास्ति, अर्थात् अनपत्यभिन्नार्थः यत्र अस्ति। अनपत्यभिन्नार्थः कः? अनपत्यभिन्नार्थः अपत्यार्थः। तर्हि सः अपत्यार्थः यत्र अस्ति तस्मिन् पक्षे तत्र टिलोपः न भवेत्। प्रकृतिभावः स्यात्, नाम अन् इत्यस्य प्रवृत्तिः स्यादेव। तर्हि तत्र उक्षन् अण इत्यवस्थायाम्, अपत्यार्थकः अण इत्यवस्थायाम् अन् इत्यस्य प्रकृतिभावः सञ्जातः। तर्हि तत्र उक्षन् इति यः शब्दः तस्य अकारस्य लोपः अपेक्षितः अस्ति। अन्यथा औक्षणः इति प्रयोगः न स्यात्, औक्षणः इति प्रयोगः स्यात्। नाम षकारात् परतः अकारः श्रूयेत। अतः षकारात् परस्य अकारस्य प्रकृतिभावापन्नस्यापि लोपः भवतु, तदर्थम् अग्रिमं सूत्रम् आरप्स्यते। गतपाठस्य अन्ते अस्माभिः व्याख्यायाः पङ्क्तिः इत्थं पठिता आसीत्। अपत्ये अणि टिलोपाभावे अल्लोप इति भावः इत्युच्यते इति उक्तं। ततः अग्रे अयं पक्षः उपस्थापितः अस्ति। नाम किं कथयति अग्रे पश्यन्तु। ननु प्रकृतिभावात् अल्लोपः न स्यात्, अतः आह। एवं खलु। प्रकृतिभावः केन? अन्। यतः अनपत्ये एव तत्र प्रकृतिभावाभावः औक्षम् इति रूपस्य साधनाय। अधुना तु प्रकृतिभावः जातः इति कृत्वा अल्लोपो नः इत्यनेन तत्र अकारस्य लोपः न स्यात्। तदर्थं तत्र अस्य अकारस्य लोपः स्यात्। एतदर्थं सूत्रान्तरम् आरभ्यते। तदर्थं षष्ठाध्यायः एव अस्ति, पादः सः एव चतुर्थः पादः, परन्तु इदानीं चतुर्थस्य पादस्य सर्वान्ते न स्मः, किञ्चित् उपरि आगन्तव्यम्।
पञ्चत्रिंशदुत्तरशततमं सूत्रं भवति। एवं खलु। अतः तत्सूत्रम् इदानीम् अस्माभिः अत्र पठनीयम् अस्ति। शब्दाधिकारप्रकरणे अस्माभिः अल्लोपोनः इति सूत्रं पठितम् अस्ति इति वयं जानीमः। साक्षात् अष्टाध्याय्यां ततः अग्रिममेव सूत्रं भवति। सूत्रमेवं शपूर्वहं धृतराज्ञामणि इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः अस्ति। एतेन सूत्रेण किं करिष्यति इति सामान्येन कल्पना अस्माकम् आगता वर्तते बुद्धौ। अर्थात् उक्षन् अण इत्यत्र उक्षन् इत्यत्र प्रकृतिभावापन्नस्यापि अकारस्य लोपः करिष्यते। षकारात् परतः यः अकारः तस्य लोपः करिष्यते। समीचीनं। ततः तत्र पदच्छेदः प्रथमं पदं भवति शपूर्वहन्धृतराज्ञाम् इति। शपूर्वहन्धृतराजन् इत्यस्य शब्दस्य षष्ठीविभक्तेः बहुवचनान्तम् इदं रूपं भवति। ततः अणि इति सप्तम्यन्तं भवति। शपूर्वहन्धृतराज्ञाम् इत्यत्र नाम इदं समस्तपदं भवति। अस्मिन् समस्तपदे अपि शपूर्व इत्यस्य विग्रहः ज्ञेयः। षकारः पूर्वः यस्मिन् सः शपूर्वः। समीचीनं। बहुव्रीहिः क्षन्तव्यः। सत्यम्, अत्र बहुव्रीहिः अस्ति। नाम शपूर्वहन्धृतराज्ञाम् इति समस्तपदे अपि यत् प्रथमं पदम् आश्रितं वर्तते शपूर्व इति, तस्मिन् बहुव्रीहिसमासः वर्तते। तर्हि प्रथमं शपूर्व इत्यत्र नाम समस्तपदे अपि समस्तपदं वर्तते। समासगर्भसमस्तपदम् इदं वर्तते। नाम समग्रस्य समस्तपदस्य अन्तः अपि समासः वर्तते। समग्रं समस्तपदं किम् अस्ति? शपूर्वहन्धृतराज्ञाम् इति समग्रं समस्तपदं वर्तते। अस्य समस्तपदस्य अन्तः अपि यानि पदानि श्रूयन्ते, प्रथमं यत् पदं वर्तते शपूर्व, तत्रापि समासः वर्तते। स च समासः अधुनैव अस्माभिः विगृहीतः। षकारः पूर्वः यस्मिन् सः शपूर्वः। समीचीनम्। एवञ्च बहुव्रीहिसमासः अत्र भवति। इदानीं समग्रस्य विग्रहं कुर्मः। शपूर्वश्च हञ्च धृतराजा च शपूर्वहन्धृतराजानः तेषां शपूर्वहन्धृतराज्ञाम् इति। समीचीनम्। एवं रीत्या इतरेतरद्वन्द्वसमासः अत्र वक्तव्यः। समीचीनम्। अत्र काचित् शङ्का स्यात् भवतां, भोः धृतराज्ञाम् इति रूपं कथम्, अथवा धृतराजा इति रूपं कथम्? एवं खलु। तत्र राजाः सखिभ्यश्टच् इति समासान्तः कुतो न भवति? वा न वा? इति चेत् राजन् इति शब्दान्तात् तत्र टच् प्रत्ययः यः भवति सः तत्पुरुषस्थः प्रसङ्गः। राजन् अहन् सखी इत्येवम् अन्तात् प्रातिपदिकात्
टच् इति प्रत्ययः भवति, तत्र तत्पुरुषात् इत्यपि अनुवर्तते। अत्र अस्माभिः तत्पुरुषः एव आश्रयणीयः इति नास्ति, बहुव्रीहिः अपि आश्रयितुं शक्यते खलु। धृतः राजा येन, धृतः नाम धारितः अथवा पोषितः, दुधाय ध्रिय धारणे इति धातोः क्तान्तरूपमिदं भवितुम् अर्हति। तर्हि बहुव्रीहिः यदि आश्रीयते तर्हि तु समासान्तः टच् न स्यात्, अथवा प्रकारान्तरेण कदाचित् टच् अत्र बहुव्रीहौ अपि प्राप्यमाणः स्यात्, तर्हि समासान्तस्य क्वाचित्कम् अनित्यत्वम् अपि अस्माभिः क्वचित् प्रपञ्चवेलायां पठितम् आसीत्। अतः अनित्यत्वादपि अत्र समासान्तः वारयितुं शक्यते इति सद्यः मम काचित् मतिः। मूले अथवा व्याख्यासु क्वचित् एषः विचारः चर्चयिष्यते यदि वयं चर्चयिष्यामः, अन्यथा एतावता एव अस्माभिः अत्र समाधानम् अवगन्तव्यं। विशेषं यदि भवन्तः श्रोतारः अत्र पश्येयुः तर्हि अवश्यम् अहमपि ज्ञापनीयः इति सविनम्रं सम्प्रार्थये। भवतु। अणि इति द्वितीयं पदम्, अण इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं तद्भवति। इतः पूर्वं यत् सूत्रं पठितम् अल्लोपोनः, तत्सूत्रं समग्रमपि अत्र अनुवर्तते। भस्य अङ्गस्य इति अधिकारद्वयस्य परिधौ इदं सूत्रं भवति। समीचीनं। तत्र किं कथयति व्याख्याता, ननु प्रकृतिभावादल्लोपो न स्याद् अत आह शपूर्वहन् इति। तदेव अनुवृत्त्यादिकं कथयति सोऽपि अल्लोपोनः इत्यनुवर्तते, भस्य इत्यधिकृतम् अङ्गस्य इत्यपि भवति बहुतु नाम। तदाह शपूर्व इति ताक्षण इति, तत्र सूत्रार्थं पश्यन्तु। मूले शपूर्वः यः अन्, नाम तादृशः अन् यस्मात् पूर्वः षकारः अस्ति, सः अन्। तस्य हनादेः च शः पूर्वः यः अन्, अपि च हनादेश्च, हनादयः के सन्ति? शपूर्वानन्तरम् एकः हन् अस्ति, ततः धृतराजन् अस्ति। अतः हन् शब्दानन्तरं यः आदि इति शब्दः पठितः सूत्रार्थकरणसमये, तेन धृतराजन् इति शब्दः अपि तत्र ग्राह्यः। समीचीनम्। अतः आहत्य किम् अवगन्तव्यं? शः पूर्वः यस्मात् सः अन् इति एकः अयम् अन्, द्वितीयः हन् इति धातुः, तृतीयः धृतराजन् इति शब्दः। तत्र उच्यते एतेषां भस्य अतः लोपः अणि, नाम एते यदा भसौञ्जकाः भवन्ति तदैव नान्यथा। एतेषां भस्य नाम भसौञ्जकस्य अतः नाम अकारस्य लोपः भवति कदा? यदा अण् इति प्रत्ययः परतः भवति तदा इति। एवं किल? तत्र उदाह्रियते, मूले पश्यन्तु। औक्ष्णः, तदेव गतसूत्रस्य प्रत्युदाहरणम् अपि इदं भवति। अनपत्ये किम् उक्ष्णो अपत्यम् औक्ष्णः, अपि च अस्य सूत्रस्य उदाहरणमपि भवति। कानिचन उदाहरणानि तादृशानि भवन्ति।
तदेकमेव उदाहरणं कस्यचित् सूत्रस्य उदाहरणं भवति, कस्यचित् सूत्रस्य प्रत्युदाहरणं भवति। समानस्य एव कार्यस्य कर्तव्यतायाम् अकर्तव्यतायां च। समीचीनम्। अतः अत्र औक्षन् अण् इत्यवस्थायाम् अथवा औक्षन् अ इत्यवस्थायाम् औक्षन् इत्यस्य यः अन् इत्यस्य अकारः वर्तते सः षपूर्वः अस्ति। यतः तस्मात् पूर्वं ककारोत्तरवर्ती ष इति व्यञ्जनम् अस्ति, अतः षपूर्वत्वम् अस्य वर्तते। षपूर्ववत्वम् अस्य अस्ति इति कृत्वा लोपः भवति। अतः षकारात् परतः औक्षन् अ इत्यत्र षकारात् परतः अ न तिष्ठति। अतः औ क ष न औक्ष्ण अ औक्ष्ण, ततः षत्वं णत्वं नकारस्य णकारः अडकुपाङ्नुम् इत्यादिना। समीचीनम्। अथवा तत्र सत्यम् अडकुवाङ्नुम् इत्यादि अथवा रसाभ्यां नोणः इत्यादिना वा। अयञ्च एतादृशः विचारः अल्लोपो नः इत्यत्रैव अस्माभिः सूत्रपठनसमये ज्ञातः आसीत्। तत्र उभयथापि अत्र णत्वं सम्भवति इति तादृशं व्याख्यानम् अल्लोपो नः इत्यत्र सविस्तरम् अस्माभिः व्यधायि। एवं किल। तर्हि अकारस्य लोपः भवति औक्ष्णस् सु सस्य ऋत्वविसर्गस्य औक्ष्णः इति रूपं सिद्धं भवति। समीचीनम्। एतादृशम् अन्यदपि उदाहरणमेकं प्रस्तूयमानं वर्तते। किं? ताक्ष्णः इति। तत्र विग्रहः कथम् इति चेत् तक्षणः अपत्यं। तक्षा कः भवति? यः काष्ठादीनाम् उपकरणानां निर्माणं करोति सः तक्षा भवति। उक्षा कः भवति इति गत उदाहरणे उक्तमेव। अतः षपूर्वस्य अनः अकारस्य लोपस्य इदं द्वितीयम् उदाहरणम् अत्र प्रस्तूयमानं वर्तते। तत्र तक्षणोपत्यम् इत्यस्मिन् अर्थे तस्यापत्यम् इत्यनेन अण् भवति। अन्याः सर्वाः अपि प्रक्रियाः आदिवृद्धिः षपूर्वहन् धृतराज्ञामणि इत्यनेन षकारात् परतः विद्यमानस्य अकारस्य लोपः ताक्ष्ण ताक्षण इति सिद्ध्यति। ततः णत्वं भवति। ताक्ष्ण सुप्रत्ययः सस्य वृत्तविसर्गे सति ताक्ष्णः इति रूपं तत्र सिद्धं भवति इति अस्माभिः तत्र विस्तरेण यथा प्राक्तनं रूपं निर्मितं तद्वद् इदमपि। व्याख्याता किं कथयति तत् पश्यामः। तक्षणोण उपसङ्ख्यानम् इति कारिलक्षणण्यस्य अपवादोऽयम् इति। तत्र तक्षणोण उपसङ्ख्यानम् इति एकं वार्तिकं वर्तते। समीचीनम्। तत्र कथयति इति कारिलक्षणण्यस्य अपवादः अण्। अस्तु अस्तु। तत्र वार्तिकेन किमुच्यते? यद्यपि इदं वार्तिकं पठिष्यते, तत्र अस्माभिः अचिरेण एव अस्मिन्नेव अपत्याधिकारप्रकरणे एव सूत्रं पठिष्यते। सेनान्तलक्षणकारिभ्यश्च इति तत्र उच्यते। यत् एभ्यः
ण्यप्रत्ययः नाम तत्र ण्यप्रत्ययस्य प्रसङ्गः वर्तते। कुर्वादिभ्यो ण्यः इत्यतः ण्य इति अनुवर्तते। तत्रैव तक्षणोण उपसङ्ख्यानम् इत्युच्यते। तर्हि तत्र उच्यते, किमुच्यते नाम तक्षणोण उपसङ्ख्यानम् इति वार्तिकं तत्र पठ्यते। तेन वार्तिकेन तक्षन् इत्यस्मात् शब्दात् अण् इति प्रत्ययः ण्यप्रत्ययस्य बाधं कृत्वा अग्रे वक्ष्यते इति अभिप्रायः। यतः सेनान्तलक्षणकारिभ्यश्च इत्यनेन तत्र तेन सूत्रेण अत्र वस्तुतः तक्षन् शब्दात् ण्यप्रत्ययः प्राप्तः अभूत्, परन्तु सः तु अत्र न भवति। अत एव तत्र ण्यप्रत्ययः न अणप्रत्ययः भवतु इति कृत्वा तत्र वार्तिकम् एकम् आरभ्यते। तद्वार्तिकम् आचार्येण अग्रे पठिष्यते। तेन अत्र अण् इत्यर्थः। समीचीनम्। एवञ्च तत्र अणि सति अन् इत्यस्य यः नाम तक्षन् इत्यस्य यः अन् अस्ति तस्य प्रकृतिभावः भवति अन् इत्यनेन, परन्तु शपूर्वत्वम् अस्य वर्तते इति कृत्वा शपूर्वहन्तृत्राज्ञामणि इत्यनेन अनः अ इत्यस्य लोपः भवति। अतः तक्ष न अ आदिवृद्धिः, ताक्ष न अ ताक्ष्ण णत्वं, ताक्षण सुप्रत्ययः सस्य ऋत्वविसर्गे सति ताक्षणः इति प्रयोगः तत्र भवति। समीचीनम्। इति शपूर्वस्य अनः अ इत्यस्य लोपस्य उदाहरणम् अणिपरतः दत्तं। नाम औक्षणः ताक्षणः इति उदाहरणद्वयं सम्भवति इत्यर्थः। वृत्तिकारेणापि इदमेव उदाहरणद्वयं तत्र गृहीतं वर्तते। इदानीम् इतः अग्रे द्वितीयं विषयं पश्यन्तु। शपूर्वस्य अनः लोपः जातः। इदानीम् अग्रे हन् इत्यस्य अकारस्य लोपस्य उदाहरणं भवति भ्रौणघ्नः इति। नाम भ्रूणस्य हननं करोति यः सः तस्य अपत्यं पुमान् भ्रौणघ्नः भवति इत्यर्थः। समीचीनं। तर्हि कथमत्र प्रक्रियायाः आरम्भः कर्तव्यः? आदौ तत्र भ्रूणहन् इति शब्दः साधनीयः। तत्र भ्रूणं हन्ति इत्यस्मिन् अर्थे ब्रह्मभ्रूणवृत्रेषु क्विप् इत्यनेन सूत्रेण भ्रूण उपपदपूर्वकात् हन् धातोः क्विप् प्रत्ययः भवति, तस्य सर्वलोपः भवति, हन् इत्येव अवशिष्यते। भ्रूणहन् इति प्रातिपदिकं सिद्धं भवति। भ्रूणहन् इत्यस्य पुल्लिङ्गे भ्रूणः, भ्रूणहनौ, भ्रूणहनः एवं रीत्या रूपाणि भवन्ति। समीचीनं। तत्र भ्रूणहन् इत्यस्य अपत्यं पुमान् भ्रौणघ्नः इति रूपं साधनीयम् अस्माभिः वर्तते। अतः लौकिकविग्रहः अत्र भवति भ्रूणघ्नः अपत्यम् इति। अलौकिकविग्रहः भवति भ्रूणहन् ङस् इति। तस्यापत्यम् इत्यनेन प्रकृते अण् इति प्रत्ययः अपत्यार्थकः भवति भ्रूणहन् अ इति। ततश्च अणः णित्वात् आदिवृद्धिः भ्रौणहन् अ। समीचीनं। भ्रौणहन् अ इत्यवस्थायाम् इदमेव सूत्रं यदस्माभिः अत्र पठ्यमानम् अस्ति। किं?
शपूर्वहन् धृतराज्ञामणि, तत्र हन् इत्यपि अस्ति, भवन्तः पश्यन्तः स्युरेव। अतः तस्य हन् इत्यस्य यः अ वर्तते तस्य लोपः भवति। किम् अवशिष्यते? भ्रूणः नाम व्यञ्जनरूपः ह, ततः न, भ्रूणह्न इति। अण तु अस्ति एव, आदिवृद्धिरपि भविष्यति। भ्रौण भ्रौण भ्रौणः, ततः प्राक्तनस्य अकारस्य लोपः खलु कृतः। अतः भ्रौण नैव, भ्रौणः न, हकारात् परतः, णकारात् परतः अकारस्तु तथैव अस्ति भ्रूणशब्दस्य। अतः भ्रौण ह न अ। समीचीनम्। इदानीम् एकं सूत्रं होहन्ते ण्येषु इत्यनेन सूत्रेण भ्रूण ह न इत्यत्र यः हकारः तस्य स्थाने घकारः वर्णः आगच्छति कुत्वात्, कुत्वेन। अतः भ्रौणघ्न भ्रौणघ्न इति प्रातिपदिकं सिद्ध्यति। तस्य ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति भ्रौणघ्नः इति रूपम् अस्माकं सविधे उपलभ्यते। तर्हि वयं दृष्टवन्तः अस्मिन् प्रयोगे यद् भ्रौणहन् इत्यत्र कथं शपूर्वहन् धृतराज्ञामणि इत्यनेन सूत्रेण तत्र लोपः क्रियते। कस्य लोपः क्रियते इति। इदानीं तत्र तृतीयः शब्दः अग्रे अस्ति अस्माकं पुरतः। स च एवं धृतराज्ञः अपत्यं धार्तराज्ञः इति। अस्य उदाहरणस्य विषये व्याख्यात्रा तत्र चर्चा एव न कृता अस्ति, अतः वयं तत्र एतदुदाहरणं साधयामः। तत्र धृतराजन् इत्यस्मात् शब्दात् तस्यापत्यम् इत्यस्मिन् अर्थे अण् इति प्रत्ययः भवति। समीचीनम्। ततः आदिवृद्धिः भवति, ऋ स्थाने आर् इति वृद्धिः भवति। धार्तराजन् इति। धार्तराजन् इत्यवस्थायां शपूर्वहन् धृतराज्ञामणि इत्यनेन सूत्रेण तत्र जकारात् परतः विद्यमानः यः अकारः तस्य अकारस्य लोपः क्रियते। धार्तराज न अ, ततः धार्तराज न अ इत्यवस्थायां ज न इति अस्ति खलु। तत्र नकारः यः अस्ति तस्य स्थाने ञ इति वर्णः आगच्छति। स्तोः श्चुनाश्चुः इति श्चुत्वविधानेन। यच्च श्चुत्वविधानम् अस्माभिः तत्र सन्धिप्रकरणे पठितमेव। ततः धार्तराज्ञ नाम ज य संयोगे ज्ञ इति भवति। अतः धार्तराज्ञ इति शब्दः सिद्धः भवति। तस्य प्रथमाविभक्तेः एकवचने सुप्रत्ययः आयाति। सस्य ऋत्वे विसर्गे सति धार्तराज्ञः इति उदाहरणं तत्र सिद्धं भवति। इति तृतीयम् उदाहरणम् अस्य सूत्रस्य शपूर्वहन् धृतराज्ञामणि इति। अस्मिन्नपि तदेव अन् इत्यनेन यः अन् इति वर्तते तस्य प्रकृतिभावः प्रकृतिभावस्तु अस्ति एव, परन्तु प्राप्तप्रकृतिभावस्यापि अन् इत्यस्य अकारस्य लोपविधानार्थं शपूर्वहन् धृतराज्ञामणि इति सूत्रम् आरभ्यते। साक्षात् अल्लोपो नः इति सूत्रानन्तरं तत्र षष्ठाध्याये। समीचीनम्। ततः अग्रे प्रत्युदाहरणम् एकं प्रदत्तं, पश्यन्तु।
शपूर्व इति किं नाम तत्र प्रथमः यः विषयः उक्तः त्रयाणाम् अनः अकारस्य लोपः उक्तः खलु केषां शपूर्वः यः अन् तस्य हन् इत्यस्य यः अन् धृतराजन् इत्यस्य च यः अन् तस्य अकारः लुप्यते समीचीनम् तर्हि तत्र प्रथमः यः विषयः उक्तः नाम शपूर्वः यः अन् तस्य अ इत्यस्य लोपः भवति तद्विषये पृच्छति शपूर्व इति किं नाम एषः यः अन् अस्ति सः अन् यदि शपूर्वः नास्ति नाम अस्मिन् यः अन् वर्तते तस्मात् पूर्वं यदि तत्र ष इति वर्णः नास्ति तदा अस्य अ इत्यस्य लोपः न भवति अतः यथा तत्र प्रत्युदाह्रियते साम्नः अपत्यं सामनः इति भवति तत्र सामन् इति शब्दात् अपत्यार्थे अण् इति प्रत्ययः भवति पर्जन्यलक्षणप्रवृत्त्या आदिवृद्धिः सामन् अ अत्र शपूर्वत्वम् अनः नास्ति इति कृत्वा शपूर्व इति व्यवस्था अर्थात् शपूर्वहन् धृतराज्ञा इत्यादि व्यवस्था अत्र न प्रवर्तते अतः सः अ तथैव तिष्ठति अतः सामन् असामन सुप्रत्ययः सस्य रुत्तविसर्गे सति सामनः इति रूपं तत्र सिद्धं भवति समीचीनम् इति एतावान् विशेषः नैव अग्रे इतोपि एकं प्रत्युदाहरणं दत्तमस्ति पश्यन्तु तदपि व्याख्यात्रा न चर्चितं प्रायः अविशेषादेव न चर्चितं स्यात् अतः कथयति अणिकिं ताक्षण्यः इति तत्र अणिपरतः एव एषा व्यवस्था अस्ति शपूर्वहन् धृतराज्ञामणि इति यत्र तु अणप्रत्ययः परतः नास्ति तत्र तु एषा व्यवस्था नास्ति तत्र ण्यप्रत्ययः सेनान्तलक्षणकारिभ्यश्च ण्यप्रत्ययः तत्र यस्मिन् पक्षे भवति तस्मिन् पक्षे तत्र एषः यः अवर्तते अन् इत्यस्य यः अवर्तते तस्य लोपः न भवति अस्य ण्यप्रत्ययस्य विधानमपि सेनान्तलक्षणकारिभ्यश्च इत्यत्र अस्माभिः पठिष्यते अस्मिन् विषये व्याख्यात्रा उक्तमस्ति पश्यन्तु किम् उक्तवान् सेनान्तलक्षणकारिभ्यश्च इति ण्यः एतेन ण्यप्रत्ययः भवति इति कारिलक्षणण्यस्य अपवादः अण् भवति तच्च स च भेदः अग्रे स्पष्टः भविष्यति क्व तक्षणोण उपसङ्ख्यानं यतः अस्माभिः अणप्रत्ययपक्षे अपि ताक्षणः इति रूपं साधितं प्रकृते सेनान्तलक्षण इत्यनेन ण्यप्रत्ययः वर्तते अतः ण्यप्रत्यये परतः तु शपूर्वहन् इत्यादिना सूत्रेण अनः अ इत्यस्य लोपः न भवति सः तथैव तिष्ठति इत्यर्थः अतः तक्षन् इति शब्दात् ण्यप्रत्ययः तस्य य अवशिष्यते आदिवृद्धिः ताक्षन् य ताक्षन् य इत्यवस्थायाम् एषः अन् प्रकृत्या तिष्ठति नाम प्रकृतिभाव एव अस्य भवति यथा सामन् इत्यत्र ताक्षन् य मेलनेन ताक्षण्य ततः णत्वं भवति ताक्षण्य सुप्रत्ययः सस्य वृत्तविसर्गे सति ताक्षण्यः इति रूपं भवति समीचीनम्
इति अयं कश्चन विशेषः अस्मिन् सूत्रे अस्माभिः पठितः। अस्य सूत्रस्य च विषयः इदानीं समाप्तिं च गतः। इदानीं षष्ठाध्यायस्थां प्रकृतिभावव्यवस्थाम् एतैः कतिपयैः सूत्रैः उक्त्वा पुनः तत्र चतुर्थाध्यायं प्रविशति ग्रन्थकारः। इदानीम् अग्रे एषः ते तद्राजाः इति सूत्रं 470-तमं सूत्रं भवति। तावत्पर्यन्तं चतुर्थाध्यायस्थानि एव सूत्राणि वक्ष्यति। ततः परम् एकं द्वितीयाध्यायस्य सूत्रम् आगमिष्यति, तद्राजस्य बहुश्रुतेनैवास्त्रियाम् इति। ततः पुनः चतुर्थाध्यायस्य एव अपत्याधिकारस्य एव तत्र सूत्राणि पादस्य आन्तं प्रकरणस्य अपत्याधिकारप्रकरणस्य आन्तम् अस्माभिः पठनीयानि सन्ति। अतः चतुर्थाध्यायोन्मुखाः अधुना वयं भवामः। तत्र अग्रिमं सूत्रं भवति यत् तदस्ति क्षत्राघः इति। तत्र टीकायाः सम्पादकेन न, परन्तु ग्रन्थस्य सम्पादकेन अष्टाध्याय्याः सूत्रसङ्ख्यालेखने कश्चन दोषः आचरितः अस्ति। अतः तं दोषं भवन्तः परिष्कुर्वन्तु इति अहं वदामि। यदि भवतां सविधे अपि भवतां हस्ते अपि तत्र इदमेव प्रकाशनं वर्तते, रामलाल् कपूर् ट्रस्ट् इति संस्थातः प्रकाशितं प्रकाशनं यदि भवतां हस्ते अस्ति तर्हि तत्र पश्यन्तु, सूत्रमस्ति खलु क्षत्राघः इति। एषः सूत्रसङ्ख्यामग्रे लिखति चतुर्थाध्यायस्य चतुर्थपादस्य 38-तमं सूत्रम् इति कथयति। चतुर्थाध्यायस्य चतुर्थपादस्य 38-तमं सूत्रं क्षत्राघः इति नास्ति। तत्सूत्रं किमस्ति इति चेत् भवन्तः अष्टाध्यायीम् उद्घाटयन्तु, पश्यन्तु। तत्र मये च चतुर्थाध्यायस्य चतुर्थपादस्य 38-तमं सूत्रमस्ति मये च। इदं तु यत् सूत्रम् अस्माभिः अत्र वर्तते पठ्यमानम्, इदं सूत्रं तु प्रथमपादस्य अस्ति इति अवधेयम्। किञ्च अस्याः एव टीकायाः अनुकरणं कुर्वता द्वित्रैः आधुनिकैः सम्पादकैः अपि अस्य सूत्रस्य सङ्ख्या एषा एव लिखिता अस्ति, 44138। अग्रिमेषु सूत्रेषु अपि यथावत् अनुकरणं कृतं वर्तते, परन्तु तथा नास्ति भोः। इमानि सूत्राणि चतुर्थपादस्थानि न वर्तन्ते, अपि तु अग्रे विद्यमानानि सूत्राणि इदानीं प्रथमाध्यायस्य एव वर्तन्ते, प्रथमपादस्य एव वर्तन्ते। अतः एतां सङ्ख्यां कृपया परिष्कुर्वन्तु। यदि भवतां पुस्तकेषु परिष्कृता एव एषा सङ्ख्या वर्तते, 41138 एवं रूपेण एव अस्ति, अन्यत् सर्वं सम्यक् अस्ति, पादसङ्ख्या सम्यक् नास्ति तावदेव। पादसङ्ख्यास्थाने
एकम् इति स्थापयन्तु। अर्थात् चतुर्थाध्यायस्य प्रथमपादस्य 38+100तमम् इदं सूत्रं भवति। एतादृशाः प्रमादाः लेखनदोषवशात् जायन्ते अथवा कदाचित् अस्माकं पुरतः तत्र अष्टाध्यायीग्रन्थः न भवति, तदापि एषा समस्या भवति, अथवा अष्टाध्याय्याः सूत्रपरिचयः न भवति प्रकरणशः। अतः मुहुर्मुहुः अवश्यं मया कथ्यते, यदा वयं यत्किमपि सूत्रं पठामः कौमुद्याम्, अवश्यं पुरतः अष्टाध्यायी अस्माकं सविधे भवेदेव। दीक्षितेन कौमुदी रचिता कुतः? अष्टाध्यायीक्रमं ज्ञात्वा, काशिकां दृष्ट्वा, अन्यथा कथं? ततः एव प्रकरणज्ञानं तस्य अभूत्। अतः वास्तविकानि प्रकरणानि तु अष्टाध्यायीस्थानि एव। अत्र तु प्रक्रियाक्रमः तावदेव। अतः वयं कौमुदीं न अष्टाध्यायीं पठन्तः स्मः इति मत्वा कौमुद्याः अध्ययनं कर्तव्यं भवतु नाम। क्षत्राद्घः इत्यस्मिन् सूत्रे द्वे पदे स्तः प्रथमं पदं क्षत्रात् इति। तच्च पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। द्वितीयं पदं भवति घः, तद् प्रथमान्तं भवति। तस्यापत्यं समर्थानां प्रथमाद्वा तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि अनुवर्तते। समीचीनं। किं कथयति व्याख्याता तत् पश्यन्तु। सूत्रार्थं न कथयति, मूले अपि सूत्रार्थं न कथयति। कुतः? अविशेषात्। तर्हि सूत्रार्थः अस्माभिः ज्ञातव्यः। क्षत्रप्रातिपदिकात् नाम क्षत्र इति शब्दः यः सूत्रे पठितः पञ्चम्यन्तनिर्देशद्वारा, तस्मात् अपत्ये अर्थे घ इति प्रत्ययः भवति। क्षत्रस्य अपत्यं क्षत्रियः इति तत्र रूपं सिद्ध्यति। क्षत्र इत्यस्मात् शब्दात् घ इति प्रत्यये सति व्याख्याता तत्र प्रक्रियां कथयति पश्यन्तु। घस्य इयादेशे यस्येति च इति इकारलोपः। एवं खलु? घस्य इयादेशे सति यस्येति च इत्यनेन इति अकारलोपः। इकारलोपः न अकारलोपः, अर्थात् क्षत्र घ इत्यवस्थायाम् आयनेयीनीयः फडगजघां प्रत्ययादीनाम् इत्यनेन सूत्रेण ईय इति आदेशः घस्थाने भवति। एवं खलु? ततः घ इत्यत्र केवलस्य घकारस्य स्थाने एव यदि ईयादेशः भवति तर्हि ईयादेशे अकारः उच्चारणार्थः मन्तव्यः। इ इति यकारान्तः अयम् आदेशः मन्तव्यः। तर्हि तत्र क्षत्रा इय भत्वात् रेफोत्रवर्तिनः अकारस्य लोपः भवति। क्षत्र इय, इय इति न इय, ह्रस्व इकारः अत्र वर्तते आदेशे। अतः क्षत्र इय क्षत्रिय सुप्रत्ययः सस्यऋत्वविसर्गे सति क्षत्रियः क्षत्रियः इति रूपं सिद्धं भवति। समीचीनं। मूले कथयति जातौ इत्येव इति। जातित्वगम्यमाने एव इति कथयति, परन्तु क्षत्राद्घः इत्यत्र जातिः सत्यं सत्यं गतसूत्रं पठितं, तत्र सम्बन्धः स्थापनीयः। कः? राज्ञो जाता वेवेति वाच्यं, प्रायः ततः एव जातौ इति अत्रापि स्वीक्रियमाणम् अस्ति ग्रन्थकारेण। अतः जातौ एव इति। अतः तत्र राजश्वशुराभ्यां यत् इत्यत्र यद्वार्तिकं पठितं राज्ञो जाता वेवेति वाच्यम् इति,
तत्र जातिविषयमादाय अस्माभिः यदुदाहरणं प्रत्युदाहरणं च पठितं तत्सदृशी एव बुद्धिः अत्रापि कर्तव्या इत्यर्थः। समीचीनम्। अस्तु। ततः अग्रे मूले किमुक्तं? जातौ इत्येव क्षात्रिरन्यः इति कथयति। नाम क्षत्रियात् क्षत्रियायां भार्यायाम् उत्पन्नः यः सः क्षत्रियः, तत्रैव च जातित्वं गम्यते। अग्रे कथयति क्षत्रात्, व्याख्यातारं पश्यन्तु, क्षत्रात् शूद्रादौ उत्पन्नः कः? क्षात्रिः। तत्र क्षत्रशब्दात् घप्रत्ययः न भवति, अपि तु सामान्येन उत्सर्गेण तत्र अकारान्तात् इञ प्रत्ययः अत इञ इत्यनेन भवति। अतः क्षत्र इञ, क्षत्रिय, क्षन्तव्य, क्षत्र इञ आदिवृद्धिः, क्षात्र इ भत्वात् अलोपः, क्षात्रि सुप्रत्ययः सस्य ऋत्विसर्गे सति क्षात्रिः इति रूपं सिद्धं भवति। एवं खलु? अतः क्षत्रियः क्षात्रिः इति प्रयोगश्रवणेनैव तत्र अर्थभेदः अस्माभिः स्फुटीकर्तव्यः इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रम् इत्थं भवति, कुलात् खः इति। साक्षात् अग्रिममेव सूत्रं वर्तते। अत्रापि सङ्ख्यालेखने मम सविधे या प्रतिः अस्ति तत्र दोषः अस्ति। चतुर्थः पादः लिखितः वर्तते, चतुर्थः पादः नास्ति, प्रथमः पादः अस्ति, चतुर्थस्तु अध्यायः वर्तते इति। समीचीनम्। एवं तर्हि तत्र कुलात् इति प्रथमान्तं पदं भवति, क्षन्तव्यः। प्रथमं पदं पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचने भवति इत्यर्थः। खः इति द्वितीयं पदम् अत्र भवति, तत्र प्रथमाविभक्तेः एकवचनान्तं खः इति पदं भवति। समीचीनम्। अतः तत्र तस्यापत्यं समर्थानां प्रथमाद्वा तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति यथावत् अत्रापि अनुवर्तते। तत्र मूले तु सूत्रार्थः नोक्तः, शेषपूर्णेन व्याख्यात्रासूत्रार्थः उच्यमानः वर्तते। किं कथयति? अपत्ये इति शेषः। नाम कुल इति शब्दात् अपत्यार्थे ख इति प्रत्ययो भवति इत्यर्थः। तर्हि किमुच्यते? कुलीन इति उदाहरणं। कुलशब्दात् ख प्रत्यये सति आयनेयीनीयः फडखचगां प्रत्ययादीनाम् इत्यनेन सूत्रेण ख स्थाने ईनादेशः। कुल ईन भत्वात् लकारोत्तरवर्तिनः अकारस्य लोपः, कुल ईन कुलीन सुप्रत्ययः सस्यविसर्गे सति कुलीनः इति रूपं सिद्धं भवति। समीचीनं। तदेव अग्रे उक्तवान्, खस्य ईनादेशः तावदेव। इदानीम् अत्र विचारान्तरं किञ्चन कर्तव्यम् अस्ति। तस्य विचारस्य अवतरणिकाम् उपस्थापयामः। विशेषः अग्रिमे पाठे पठिष्यते। कथयति व्याख्याता, ननु समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकं प्रायः श्रवणेन एव भवन्तः स्मृतवन्तः स्युः यद् अस्माभिः इदं वार्तिकं कुत्र पठितम् इति। एवञ्च वयं स्मृतवन्तः यत् येन विधिस्तदन्तस्य च इति, येन विधिस्तदन्तस्य इत्यत्र तदन्तविधिपठनसमये तदन्तविधेः निषेधप्रसङ्गे
वार्तिकं तत्र उक्तं समासप्रत्ययविधौ प्रतिषेधः इति। समासे कृष्णपरमश्रितः इति तत्र उदाहरणं दृष्टं, प्रत्ययविधौ प्रतिषेधपक्षे च नडादिभ्यः फक् इति उदाहरणं दृष्टं। तेन सौत्रनाडायनः इत्यादयः प्रयोगाः न भवन्ति इति अस्माभिः तत्र दृष्टं। समीचीनं। तदेव अत्र वदन्नस्ति। किं कथयति पश्यन्तु। ननु समासप्रत्ययविधौ इत्यतः अग्रे भवतु, पक्षः अपि अग्रिमे एव पाठे उपस्थापयिष्यते। अद्य तावत् अस्मिन् पाठे एतावदेव भवतु। अत्रैव मङ्गलं कुर्मः। मुनित्रयीन् नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितप्रकरणस्यास्य तत्र 33 पाठः एषः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।